मेदेव सदा त्वदीया दया तरंगानुचराः कटाक्षाः श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुं। श्री गुरुभ्यो नमः। वंदे संस्कृत मातरम्। सर्वेभ्यः शुभसायं। नमांसि। अद्य चतुर्थाङ्कः आरप्स्यते। पश्यामः। लघु दृश्यते एतत्। अस्तु, दृश्यते खलु सर्वेषां? प्रायः दृश्यते इति मन्ये। आं, दृश्यते। हा, अस्तु, इदानीं चतुर्थाङ्के किं किं भविष्यति इति पश्यामः। आरम्भे ततः प्रविशति पर्युत्सुको राजा प्रतिहारी च। प्रतिहारी एषा एका या तत्र द्वारपालिका इव अस्ति, सा प्रतिहारी इति भवति। राजा कथम् अस्ति? पर्युत्सुकः अस्ति। तस्य सः इदानीं कामातुरः, तस्य पुनः पुनः मालविकां द्रष्टुम् उत्सुकता अपि अस्ति, तथैव किञ्चित् भीतः अपि। अन्या कापि पश्यति इति वा अथवा अन्यैः दृश्यते इति वा पर्युत्सुकः सः आत्मगतम् एवं चिन्तयति। तामाश्रित्य श्रुतिपथगताम् आस्थया लब्धमूलः सम्प्राप्तायां नयनविषयं रूढरागप्रवालः हस्तस्पर्शे मुकुलितैव व्यक्तरोमोद्गतत्वात् कुर्यात् क्लान्तं मनसि तरुर्मां रसज्ञं फलस्य। पुनः पठामि। तामाश्रित्य श्रुतिपथगताम् आस्थया लब्धमूलः सम्प्राप्तायां नयनविषयं रूढरागप्रवालः हस्तस्पर्शे मुकुलितैव व्यक्तरोमोद्गतत्वात् कुर्यात् क्लान्तं मनसि तरुर्मां रसज्ञं फलस्य। पदविभागं पश्यामः। ताम् आश्रित्य श्रुतिपथगताम् आस्थया लब्धमूलः सम्प्राप्तायां नयनविषयं रूढरागप्रवालः हस्तस्पर्शे मुकुलित इव व्यक्तरोमोद्गतत्वात् कुर्यात् क्लान्तं मनसि जतरुः मां रसज्ञं फलस्य। अन्वयं पश्यामः। श्रुतिपथगतां, तत् प्रथमपदं भवति। श्रुतिपथगतां ताम् आश्रित्य आस्थया लब्धमूलः, तद् एकवाक्यं। श्रुतिपथगतां ताम् आश्रित्य आस्थया लब्धमूलः नयनविषयं सम्प्राप्तायां रूढरागप्रवालः हस्तस्पर्शे व्यक्तरोमोद्गतत्वात् मुकुलित इव मनसिज तरुः क्लान्तं माम्, अत्र चतुर्थपादे अस्ति, मनसिज तरुर्माम् इति विसर्गरेफ। मनसिज तरुः
क्लांतं मां फलस्य रसज्ञं कुर्यात् मनसिजतरुः क्लांतं मां फलस्य रसज्ञं कुर्यात् किं तस्य मनसि किम् अस्ति इति पश्यामः सारांशः अत्र कामवृक्षः कामः एव वृक्षः अत्र तस्य भिन्न स्थितयः भिन्नभिन्न स्तराः अत्र वर्णिताः तस्य मनसि काम इति वृक्षः कथं क्रमेण एकैकस्तरमपि कथं प्राप्नोति इति तत्पूर्वम् आङ्ग्लभाषया एकवारं पठामि पुनः पुनः वदामि आङ्ग्लम् आङ्ग्लस्य आश्रयः किमर्थम् इत्युक्ते केवलं तस्य सारांशं ग्रहीतुं किन्तु संस्कृतेनैव एकैकपदस्य अन्वयक्रमे यदा योजयामः तदा तु सुलभतया अवगन्तुं शक्यते तथापि किञ्चित् स्पष्टता भवतु इति कारणेन आङ्ग्लानुवादं वदामि तावदेव सः वदति मे द ट्री आफ् मै लव् विच् स्ट्रक् रूट् इन् द फार्म् आफ् होप् वेन् शि क्रास् द पात् आफ् मै इयर्स् तत्र श्रुतिपथगताम् इति अस्ति खलु वेन् शि क्रास् द पात् आफ् मै इयर्स् इत्युक्ते वेन् ऐ हर्ड् इति भवति तत्र तदेव श्रुतिपथगतां लिटरल् ट्रान्स्लेशन् एवं भवति किन्तु श्रुतिपथगता सा कदा कथम् अभवत् यदा अहं तस्याः विषये श्रुतवान् इति वेन् ऐ हर्ड् आफ् हर् मे द ट्री आफ् मै लव् विच् स्ट्रक् रूट् इन् द फार्म् आफ् होप् वेन् शि क्रास् द पात् आफ् मै इयर्स् आर् ऐ वेन् ऐ हर्ड् आफ् हर् अण्ड् विच् when she came within the range of my eyes put for the sprouts of passion second stage and which was covered by buds or flowers also as it were at the touch of her hand on account of my on account of my hair having stood permanently erect romodgamah romanchanam bhavati kalu tasya etadasti may the tree make me who am weak or who am sick with love sick taste the flower of its fruit astu pashyamah kim etasya artah iti tatra the king describes his growth of his passion for Malavika by means of it's an elaborate metaphor atra rupakalankarah chandah mandakranta vrittam mandakranta vritta padyanam patane prathamam chatvari akshanani jaladhi shad aga iti lakshane asti jaladhi ityukte chatvari tamashritya anantaram shad aksharani shruti pathagata गतम् अत्र तु गताम् आस्थया लब्धमूलः इति अस्ति अतः यत्र तथा सन्धिः अथवा तत् एतत् पूर्णाक्षरं जातं तादृशस्थलेषु एक युगपत् पठितुं शक्यते एकवाक्यमिव किन्तु मन्दाक्रान्तावृत्तेषु चत्वारि षट् अनन्तरं सप्तदश अक्षराणि सन्ति 4+6+7 तथा अत्र पश्यन्तु सम्प्राप्तायां नयनविषयं रूढरागप्रवालः मन्दाक्रान्ता जलधिषडगैर्म्लानतौ म्लानतौ ताद्गुरु चेदेवं लक्षणमस्ति तत्र जलधि षट् अगैः एवं तस्य लक्षणे यतिः कुत्र कुत्र पास् तत्र विरामं स्वीकृत्य पठितुं शक्यते इति किन्तु प्रथमपादे श्रुतिपथगता अनन्तरं मास्थया इति पठामः चेत् तत् सम्यक् न भवति अतः तामाश्रित्य श्रुतिपथगतामास्थया लब्धमूलः इत्येव पठनीयम् अस्तु द किङ्ग् डिस्क्रैब्स् हिस् ग्रोथ् आफ् हिस् पेशन् फार् मालविका बै मीन्स् आफ् एन् एलाबरेट् मेटफर् अत्र परम्परारूपकम् इत्यपि अस्ति अनन्तरं रत्नावली इत्यपि अलङ्कारस्य नाम इति कुत्रचित् एतद् उल्लिखितं सामान्यतः वृक्षस्य चत्वारः स्टेजस् स्तराः भवन्ति फस्ट् इट् विल् रूट्स् मूलानि भवन्ति अनन्तरं वृक्षः
किञ्चित् दृढः भवति अनन्तरं तत्र पल्लवाः पल्लवानि सम्भवन्ति अनन्तरं द स्प्राउट्स एक्चुअली द ट्विग्स एंड अदर थिंग्स अनन्तरं मुकुलानि भवन्ति पुष्पाणि अपि भवन्ति अन्तिमस्तरे फलानि भवन्ति एवमेव खलु वृक्षस्य वर्धनम् एवं भवति सः किं वदति श्रुतिपथगतां ताम् आश्रित्य आस्थया लब्धमूलः श्रुतिपथगतां प्रथमं महाराजः मालविकाविषये कथं ज्ञातवान् प्रथमं वसुलक्ष्मी सा धारिण्याः पुत्री चित्रे तां दृष्टवान् तस्याः विषये धारिणी देवीं पृष्टवान् किन्तु सा न उक्तवती तदा तत्रैव धारिण्याः पुत्री या क्रीडति स्म सा उक्तवती तस्याः नाम मालविका इति प्रथमं तस्याः विषये मनः आकर्षितं कथं तस्याः नाम श्रुत्वा श्रुतिपथगताम् आस्थया लब्धमूलः प्रथमं यदा तस्याः नाम कर्णमार्गे आगतम् उपस्थितं तदा किम् अभवत् तस्याः विषये अत्र कामवृक्षः तस्य मनसि इदानीं भावना अस्ति खलु प्रीतिभावना स एव वृक्षः प्रथमं किं भवति वृक्षस्य मूलं तद् रूट्स् डेवलप् अतः अत्र एतस्य कामवृक्षस्य लब्धमूलः स वृक्षस्य विशेषणं किम् अभवत् मूलं सुभद्रं जातं तस्याः विषये नाम श्रुत्वा एव कामवृक्षस्य मूलं सुदृढं जातम् अनन्तरं सम्प्राप्ता नयनविषयं सम्प्राप्तायां रूढरागप्रवालः नयनविषयं सम्प्राप्तायाम् अनन्तरं किं सा दृष्टिगोचरा नेत्रगोचरा जाता कदा नाट्यस्पर्धा जाता उभयोः नाट्याचार्ययोः स्पर्धा इति निश्चयः जातः तदा गणदासस्य शिष्यत्वेन सा तत्र नाट्यस्पर्धायां भागं स्वीकृतवती तदा एव मालविकां प्रप्रथमतया महाराजः दृष्टवान् तां दृष्ट्वा नयनविषयं सम्प्राप्तायां रूढरागप्रवालः सः यः कामवृक्षः लब्धमूलः इदानीं प्रवालः तत्र किञ्चित् पल्लवोद्गमः जातः अनन्तरं व्यक्तरोमोद्गतत्व हस्तस्पर्शे व्यक्तरोमोद्गतत्वात् मुकुलितैव पुनः तत्र केवलं किसलयाः आसन् अनन्तरं हस्तस्पर्शः कदा अभवत् सा अशोकदोहदार्थं प्रमदवनम् आगतवती तदा बकुलावलिकया सह उपविष्टवती तस्मिन्नेव समये महाराजः विदूषकः च तत्र आगतौ बकुलावलिका वदति महाराजं द्वावपि प्रणमतः तदा महाराजः ताम् उत्थापयति तस्याः हस्तौ गृहीत्वा उत्थापयति हस्तस्पर्शे किं जातं रोमोद्गमः जातः अनन्तरं मुकुलित इव तत्र किञ्चित् केवलं तत्र किसलयाः आसन् इदानीं सञ्जातमुकुलः वृक्षः इदानीं तत्र बड्स् मुकुल इत्युक्ते तत्र पुष्पस्य पूर्व स्थितिः तद् अभवत् एवम् इदानीं केवलं फलस्य केवलं प्रतीक्षा अस्ति एवं मनसिजतरुः मनसिजः इत्युक्ते मन्मतः कामः कामतरुः मनसिजः एव तरुः कामवृक्षः मां मनसिजतरुः क्लान्तं मां क्लान्तम् इत्यपि अस्ति पाठान्तरे कान्तम् इत्यपि अस्ति उभयत्र अर्थः
यद्यपि भिन्नः भवति तथापि बाधा न भवति। क्लान्त इत्युक्ते विरहावस्थया अतीव क्षीणः जातः, एषः रसहीनः जातः इति। कान्तः तस्याः प्रियकरः, कान्तं माम् इत्युक्ते तस्याः विषये यः आसक्तिमान् अस्ति तादृशं माम् इति भवति, अथवा विरहपीडया क्षीणं माम् फलस्य रसज्ञं कुर्यात्। अत्र पश्यतु क्लान्तम् अनन्तरं रसज्ञं, यतः केवलं फलम् इति नास्ति, रसभरितं फलम् आस्वादयुतम् इत्युक्ते माम् तादृश मालविका विषये तस्याः पुनः अत्र फलशब्देन तयोः विवाहः एव अत्र प्रायः सूच्यते। तादृशरूपेण मां फलस्य रसज्ञं कुर्यात्, एवं करणीयं कुर्यात् इति तस्य आशयः एवं भवतु इति। अस्तु, अत्र तथैव तस्य मनस्थितिं सः आत्मनः मनस्थितिम् अतः आत्मगतम् इत्येव अस्ति सः वर्णयति। सः एवमेव मालविका विषये एव तस्य मनः लग्नम् अस्ति, मनः तत्रैव मालविका विषये एव चिन्तयन् अस्ति, अतः तत्र गौतमः नास्ति इति सः न जानाति एव। सखे गौतम तम् आह्वयति प्रकाशम् इत्युक्ते उच्चैः। तत्र प्रतीहारी आसीत् खलु, सा आगच्छति, जयतु भर्ता, महाराजस्य जयं, सा जयघोषं वदति। असन्निहितो गौतमः, असन्निहितः इत्युक्ते सन्निहितः इत्युक्ते समीपवर्ति, असन्निहितः गौतमः समीपे नास्ति, कुत्रापि गतवान् अस्ति। महाराजः तदा स्मरति, अहमेव तं प्रेषितवान् खलु, कथं विस्मृतवान् इति सः चिन्तयति आत्मगतम्। अये मालविका वृत्तान्तज्ञानाय प्रेषितः, अहमेव तं मालविका विषये किं जातम्, ईरावती तु अतीव क्रुद्धा ततः गता, सा किं वा कृतवती स्यात् इदानीम्, एवं तस्य मनसि सर्वम् अस्ति। अनन्तरं मालविकायाः का स्थितिः एवं सर्वम् अस्ति, अतः विदूषकं सः प्रेषितवान् अस्ति मालविका वृत्तान्तज्ञानाय, वृत्तान्तस्य ज्ञानाय, तत् किम् अभवत् इति ज्ञातुं प्रेषितः, मया एव प्रेषितः विदूषकः। अनन्तरं सः प्रविशति, जयतु भवान् वदति। यदा विदूषकः आगच्छति, महाराजः इदानीं प्रतीहारीं तत्र न इच्छति, यतः किमपि तत्र रहस्य वार्तालापः भवति उभयोः मध्ये, अतः सः किं करोति, जयसेने जानीहि क्व देवी धारिणी, कथं वा सरुजचरणत्वात् विनोद्यत इति, जयसेना इति तस्याः नाम, जयसेने सम्बोधनं, जयसेने जानीहि किञ्चित् गत्वा पश्यतु, ज्ञात्वा आगच्छतु, क्व देवी कुत्र अस्ति, देवी धारिणी कुत्र अस्ति, कथं वा सरुजचरणत्वात्, रुज इत्युक्ते तत्र वेदना, तस्याः इदानीं किञ्च व्रणः इति न, व्रण इस् अ वोण्ड् आक्चुलि, रुक् इत्युक्ते किमपि तत्र स्वास्थ्यं नास्ति, सरुजचरणत्वात् कथं विनोद्यत, हौ इस् शी स्पेण्डिङ्ग् हर् टैम्, अथवा तस्य विनोदः इत्युक्ते तस्याः दुःखं विस्मर्तुं कः प्रयत्नः कृतः, कथं विस्मृतदुःखा जाता इति किञ्चित् दृष्ट्वा आगच्छतु इति वदति। यतः पीडा पीडायुक्ता अस्ति, अतः किञ्चित् तद् ज्ञात्वा आगच्छतु इति जयसेनां प्रेषयति प्रतीहारी। यत् देव आज्ञापयति, यत् देवः आज्ञापयति, यथा महाराजः वदति तथैव, एतानि यद्देव आज्ञापयति, एवमेव महादेवः प्रमाणम्, एतादृशवाक्यानि पुनः पुनः नाटके
आगच्छन्ति इति निष्क्रांत सागता इदानीं राजा तथा विदूषकः द्वावेव तत्र महाराजः पृच्छति सखे को वृत्तान्तस्ते सख्याः तत्र भवत्याः इदानीं पश्यतु सख्याः तत्र भवत्याः इदानीं सा अतीव प्रिया जाता मालविकायाः अथवा धारिण्याः परिजन तथा न वदति सख्याः तत्र भवत्याः इत्युक्ते तस्याः एक अत्यन्त आत्मीय तस्याः विषये सख्याः तत्र भवत्याः इति उपयोगेन अतीव सा प्रीतिपात्रा इति ज्ञायते सखे को वृत्तान्तः कः जातः कः समाचारः ते सख्याः इत्यपि भवति भवत्याः सखी मम तु प्रियसखी तत्र भवत्याः महाराज्ञाः विषये भवति खलु तत्र भवति तत्र भवत्याः एवं तदेव शब्दम् अत्र मालविकायाः विषये अपि उपयुज्यते सः वदति यो बिडालगृहीतायाः परभृतिकायाः विदूषकस्य वाक्येषु बहवः अर्थाः स्फुरन्ति यः बिडालगृहीतायाः परभृतिकायाः तथा इति यः इत्युक्ते तथा अस्ति तस्य तथा अस्ति तस्याः स्थितिः इति बिडालगृहीतायाः बिडालः इत्युक्ते मार्जारः मार्जारेण आक्रान्ता परभृतिका परभृतिका इति कोकिलस्य नाम तत्र परैः भृता अथवा पोषिता परैः इत्युक्ते काकैः कोकिलानाम् एतद् भवति खलु काकाः काकपक्षिणः एव कोकिलस्य अण्डस्य अण्डानां पोषणमपि करोति अतः परभृतिका इति तस्य अपरं नाम यथा मार्जारेण आक्रान्तः कोकिलः भवति तथा अस्ति मालविकायाः स्थितिः इति अत्र बिडालगृहीता इति पदेन प्रायः धारिण्यः अग्रे अपि आगच्छति पिङ्गलाक्ष्या इति अस्ति प्रायः तस्याः इदानीं केचन सुन्दरीणां नेत्रे तत् कैट ऐस् ग्रे ऐस् अथवा ब्लूइश ग्रे ऐस् तथा भवति खलु सः तस्य मार्जारस्य अक्षिणी इव अक्षिणी स्यात् सा धारिणी देवी बिडालगृहीताय अतः तथा वदति विदूषकः परभृतिका एषा कोकिला इव तस्याः वचनमपि अस्ति अनन्तरं परभृतिका इति शब्देन सा तु इदानीं पराधीना अस्ति धारिण्याः आश्रये अस्ति तस्याः अधीने अस्ति तदपि परभृतिका इति पदेन सूच्यार्थः सः राजा सविषादं महाराजस्य बहु दुःखं भवति कथमिव कथमिव इत्युक्ते किं जातम् एवं कथं जातम् इति विदूषकः वदति सा खलु तपस्विनी तया अत्र पिङ्गलक्ष्म्या इति अस्ति पिङ्गलाक्ष्या इति अस्ति अतः पाठान्तराणि बहु सन्ति एतादृश ग्रन्थानां तत्र कारणम् एवं स्यात् प्रथमम् एका हस्तप्रतिः लभ्यते तस्य पुनः प्रतिकृतयः यदा भवन्ति प्रायः तत्र पुनः लेखनसमये दोषः वा अथवा अन्यत्र कुत्रापि पुनः हस्तप्रतिः लभ्यते चेत् तत्र पाठान्तरः भवति वा कारणानि बहूनि भवन्ति एवं पाठान्तराणाम् अतः तद्विषये चिन्ता मास्तु यावत्पर्यन्तं तत् अत्र हानिः नास्ति चिन्ता मास्तु किं जातमत्र अस्तु सा खलु तपस्विनी तया पिङ्गलाक्ष्या सारभाण्डभूमिगृहे मृत्युमुख इव निक्षिप्ता किमपि जा किमपि मध्ये
मात्र फलके अन्यत् किमपि आगच्छन् अस्ति इदानीं सा खलु तपस्विनी तया पिङ्गलाक्ष्या सारभाण्ड भूमिगृहे मृत्युमुखैव निक्षिप्ता सा खलु तपस्विनी तपस्विनी दीना इति अस्मिन् अर्थे भवति अथवा अथवा सापि तपति विरहतापेन तापेन सा पीडिता अस्ति इत्यपि भवति तपस्विनी इति तस्याः दीनावस्था सा मुग्धा तथा तादृशी अस्ति तया पिङ्गलाक्ष्या पिङ्गलाक्ष्या इति बिडाल इति उक्तवान् खलु तया पिङ्गल इत्युक्ते रक्तवर्ण अक्षीणी यस्याः सा पिङ्गलाक्ष्या सारभाण्ड भूमिगृहे सारभाण्ड भूमिगृहम् इत्युक्ते श्रेष्ठ वस्तूनां सङ्ग्रहः यत्र क्रियते सः सारभाण्ड भूमिगृहः यूजुअली इट्स् अट् अ सब्टेरेनियन् लेवल् सेल्लार् इति वक्तुं शक्यते सारभाण्ड भूमिगृहे मृत्युमुख इव निक्षिप्ता यथा कालस्य मुखे स्थापिता इत्युक्ते मृत्युमुखे स्थापिता इव तत्र सा निक्षिप्ता इत्युक्ते स्थापिता मालविका ननु मत्सम्पर्कम् उपलभ्य महाराजस्य इदानीं बहु चिन्ता भवति ननु मत्सम्पर्कम् उपलभ्य इत्युक्ते मम सम्बन्धम् उद्दिश्य इत्युक्ते धारिणीदेवी मालविकायाः मम च एतत् सम्बन्धं प्रमदवने यज्जातं तद् ज्ञात्वा वा एवं प्रश्नं करोति मत्सम्पर्कम् उपलभ्य अथ किं तत्र प्रष्टव्यं किं सत्यं तदेव इति एवम् अथ किम् इत्युक्ते देन् वाट् एवं वदामः तथा गौतम क एवं विमुखो अस्माकं येन चण्डीकृता देवी तस्य मनसि चिन्ता भवति कः एवं विमुखः कः एवम् अस्माकं विमुखः अस्माकं विरुद्धं कः गतवान् अहं किम् अपराधं कृतवान् अस्मि एतेन कारणेन मम विषये एवं दुष्टभावनां प्राप्तवान् कः इत्युक्ते सामान्य एतत् कः इत्युक्ते पुल्लिङ्गे अस्ति अतः पुरुषः एव इति नास्ति कः स्यात् कः मानवः स्यात् कः एवं विमुखो अस्माकं येन चण्डीकृता देवी येन कारणेन चण्डीकृता देवी कुपिता देवी धारिणी केन ईदृशं कार्यं कृतं यः अस्माकं विरुद्धं एवं कार्यं कृतवान् अस्ति एवं पृच्छति विदूषकः वदति शृणोतु भवान् सः सर्वं वृत्तान्तं श्रावयति परिव्राजिका मे कथयति विदूषकः परिव्राजिकां मिलितवान् सा एवम् एतत् सर्वम् उक्तवती परिव्राजिका मे मह्यं कथयति माम् उद्दिश्य कथयति ह्यः किल इत्युक्ते पूर्वस्मिन् दिने तत् सर्वं जातं ह्यः किल तत्र भवती इरावती रुजाविहस्तचरणां देवीं सुखं प्रष्टुम् आगता ततः सा देव्या पृष्टा किं न लक्षितो लक्षिता जनो वल्लभा इति तयोक्तं मन्दो वा उपचारः यत्ते परिजनस्य वल्लभत्वं तन्न जानासि इति सर्वं कथयति विदूषकः परिव्राजिका एतत् सर्वं तस्याः वाक्यानि एतानि ह्यः किल तत्र भवती इरावती रुजाविहस्तचरणां देवीं सुखं प्रष्टुम् आगता इरावती धारिण्याः पादवेदनाविषये ज्ञातवती सा तस्याः दर्शनार्थं तत्र भवती इरावती राज्ञी इरावती रुजाविहस्तचरणामिति एकत्र अस्ति रुजाक्रान्तचरण आक्रान्तचरण इति अस्ति अनन्तरम् अन्यदपि एकमस्ति रुजाविद्धचरण एवमपि अस्ति अस्तु
इरावति रुजा विहस्त चरणा रुजा इत्युक्ते पीडा पीडया आक्रांत चरणां देवीं धारिणीं सुखं प्रष्टुम् आगता सुखम् इत्युक्ते तस्याः वेदनायाः परिहारः जातः वा कथम् अस्ति इति तस्याः स्वास्थ्यविषये प्रष्टुं तत्र गतवती किम् इरावती केवलं तस्याः पादवेदना विषये प्रष्टुं गतवती वा न सा तु मालविकां महाराजेन सह दृष्टवती आसीत् अतः तद्विषये धारिणीं सा वक्तुम् इच्छति एतद् निमित्तं निमित्तीकृत्य सा गच्छति कारणमपि अस्ति सा प्रायः न गतवती स्यात् धारिणीं द्रष्टुम् इदानीं सखी आगत्य उक्तवती अतः एकेन निमित्तेन एतद् द्वयमपि सिद्ध्यति तस्याः कार्यं देवीं सुखं प्रष्टुम् आगता ततः सा देव्या पृष्टा अत्र देव्या पृष्टा इत्युक्ते धारिण्या ततः सा इत्युक्ते इरावती देव्या धारिण्या पृष्टा धारिणी देवी इरावतीं पृष्टवती किं न लक्षितो जनो किं न लक्षितो जनो वल्लभ इति सा किं पृच्छति प्रायः धारिणी देवी जानाति स्म इरावती प्रमदवने महाराजेन सह दोलारोहणं करोति इति अतः सा वदति किं न लक्षितो जनः वल्लभा इति भवती भवत्याः वल्लभं महाराजं तत्र दृष्टवती वा लक्षितः किं न लक्षितः जनः वल्लभः तत्र महाराजं भवत्याः वल्लभं मिलितवती वा एवं पृच्छति तयोक्तं तया उक्तं तया इत्युक्ते इरावत्या उक्तं एवं मध्ये एकत्र धारिण्याः वाक्यं भवति अन्यत्र इरावत्याः वाक्यं भवति तयोक्तं मन्दो वह उपचारः मन्दः वह उपचारः मन्दः इत्युक्ते अत्र असमञ्जसः अथवा अर्थहीनः वह उपचारः उपचार पदम् एतद् यदस्ति मन्दः यत् ते परिजनस्य वल्लभत्वं तन्न जानासि इति अत्र तस्याः आशयः एवम् अस्ति भवती तु मम वल्लभः इति उद्दिश्य माम् एवं पृच्छति किन्तु एतत्तु एतस्य एतस्य प्रश्नस्य अर्थः एव नास्ति सः अर्थहीनः जास्ति जातः यतः सः मम वल्लभः नास्ति इदानीं मन्दः वा उपचारः इत्युक्ते तथा किम् इट्स् मीनिङ्ग्लेस् फार्मालिटि अथवा ऐडल् फार्मालिटि भवति यत् किमर्थं यतः यस्मात् परिजनस्य वल्लभत्वं तत् न जानासि इदानीं कस्य वल्लभः कस्याः वल्लभः जातः सः परिजनस्य वल्लभः सः किमपि मालविका इति शब्दमपि न उच्चरति तथापि परिजनस्य वल्लभत्वम् इति केवलम् एतेन पदेन धारिणी तु अतीव चतुरा अस्ति सः अस्मादृशानां वल्लभः नास्ति इदानीं अस्मासु तस्य आसक्तिः अपि नास्ति इदानीं सः परिजनस्य वल्लभः किं तद् न जानाति भवती यदि जानाति तर्हि भवती दोहदकार्ये मालविकां प्रायः न नियोजयति स्म एतदपि सूचयति प्रायः भवती एतद्विषये मुग्धा अस्ति मालविकायाः विषये अतः भवती परिजनस्य वल्लभत्वं न जानासि इति तत्र धारिणीम् उद्दिश्य यत् प्रवृत्तं तत्सर्वं वदति महाराजः वदति इदानीं बहु कष्टं मालविकायाः इति किमर्थं भोः निर्भेदात् ऋतेऽपि मालविकायाम् अयम् उपन्यासः शङ्कयति निर्भेदः इत्युक्ते स्फुटीकरणम् इदानीं किं जातं निर्भेदात् ऋतेऽपि किमपि स्पष्टीकरणं नास्ति एव अन्यत् किमपि धारिण्याः
न ज्ञातव्यमेव मालविकायां अयम् उपन्यासः उपन्यासः इत्युक्ते इरावत्याः वागारम्भः तस्याः एतादृशवचनानि मालविकायां शङ्कयति मालविकायामेव शङ्काम् उत्पादयति परिजन केवलं परिजन इति उक्तवती खलु अतः अत्र परिजनः इत्युक्ते यत्किमपि कारणम् अथवा स्पष्टीकरणं न अपेक्षते अत्र मालविकायाः विषये एव एतदिति अतीव स्पष्टतया सा शङ्का इत्यपि न तस्याः निश्चयः एव किन्तु प्रथमं नाम श्रुत्वा एव मालविका इति मनसि तद् आगच्छति शङ्का भवति इति राजा अतीव खेदेन वदति विदूषकः अनन्तरं किं जातम् इति वदति ततः प्रायः मध्ये कुत्रचित् ततस्ततः इति अस्ति इत्युक्ते महाराजः अग्रे किं जातं किं कुत्र अस्ति मालविका अनन्तरं धारिणी किं कृतवती इति प्रष्टुं ततस्ततः इति पृच्छति ततः तया अनुनिर्बध्यमानया भवतो विनयमन्तरेण परिगृहीतार्था कृता देवी ततः अनन्तरं तया इत्युक्ते धारिण्या अनुनिर्बध्यमानया सा किं कृतवती पुनः पुनः आग्रहेण पृष्टवती इरावतीं किं किं जातम् इति पृष्टवती किमर्थम् एवं वदति प्रहेलिकारूपेण वदति किं परिजनः इत्युक्ते कः किञ्चित् स्पष्टतया वदतु इति प्रायः पुनः पुनः सा प्रश्नं कृतवती अतः तया अनुनिर्बध्यमानया धारिणी देव्या पुनः पुनः आग्रहेण पृच्छमानया एतया इरावत्या भवतः अविनयम् अन्तरेण भवतः अविनयम् अन्तरेण देवी परिगृहीतार्था कृता यदा इरावती महाराजस्य मालविकायाः विषये वक्तुम् आरब्धवती भवतः अविनयम् अन्तरेण अविनयः इत्युक्ते किम् अदाक्षिण्यवर्तनं सः मालविकायाः हस्तं गृहीतवान् आसीत् अतः तत् विना एव अग्रे सा श्रोतुमपि न इच्छति धारिणी देवी तद् तादृश तस्य वर्तनं न इच्छन्ती सा परिगृहीतार्था सा तु ज्ञातवृत्तान्ता सा अग्रे किं जातम् इति सा सर्वं ज्ञातवती परिगृहीतार्था कृता देवी इत्युक्ते सर्वं यद्यत् प्रवृत्तम् इदानीं सा देवी धारिणी जानाति राजा अहो दीर्घरोषता तत्र भवत्याः अत्र तत्र भवत्याः इति पदे इरावतीम् उद्दिश्य वदति अहो दीर्घरोषता तत्र भवत्याः दीर्घरोषता इत्युक्ते तस्याः कोपः सा इतोपि कुपिता एव अस्ति तस्याः रोषः क्षीणः न जातः दीर्घरोष इत्युक्ते पुनः पुनः तस्याः मनसि माम् उद्दिश्य पुनः रोषभावना एव अस्ति इरावत्याः अतः परं कथय अस्तु इदानीं किं कर्तुं शक्यते किम् अग्रे किम् इति वदतु अतः परं किं मालविका बकुलावलिका च निगडवत्यौ अदृष्टसूर्यपादं पातालवासं नागकन्यके इव अनुभवतः पूर्वं सारभाण्डगृहे इति उक्तवान् आसीत् सारभाण्डभूगृहम् इत्युक्ते यत्र श्रेष्ठवस्तूनि स्थाप्यन्ते तादृशस्थले मालविका अपि स्थापिता निक्षिप्ता इति अत्र वदति पातालवासमिति नागकन्यके पातालवासमिव इति मालविका बकुलावलिका च केवलं मालविका एकाकिनी न बकुलावलिका अपि अस्ति यतः सा अपि अपराधं कृतवती अतः तद् जानाति धारिणी देवी मालविका बकुलावलिका च निगडवत्यौ निगड इत्युक्ते शृङ्खला चैन् निगडवत्यौ अनन्तरं तत् स्थलं कथमस्ति अदृष्टसूर्यपादं सूर्यपादः इत्युक्ते सूर्यस्य किरणानि यत्र सः प्रदेशः कथम् अस्ति इत्युक्ते तत्र सूर्यरश्मयः अपि न प्रविशन्ति सर्वदा इट्स् वेरि क्लोस्ड् अण्ड् डार्क्
तादृशस्थलम् अतीव अन्धकारः अस्ति, पाताल इव पातालम् इव अस्ति। तत्र पाताले यथा नागकन्यकाः वसन्ति, ते तु पाताले सुखेन, तेषां लोकः नागलोकः। किन्तु एतस्य आशयः अत्र यथा इत्युक्ते पाताल इति तस्य भूगृहं खलु, अतः पातालवासः, पातालवासं नागकन्यके द्वे स्तः, अतः नागकन्यके पातालवासं यथा कुरुतः तथा तत्र एते निगडवत्यौ अदृष्टसूर्यपादं पातालवासं अनुभवतः। द्वावपि तत्र स्तः, द्वे अपि तत्र स्तः। महाराजः कष्टं, का स्थितिः तस्य, किम् अभवत्, एतस्य कारणम् अहमेव इति सः वदति। मधुररवा परभृतिका भ्रमरी च विबुद्धच्यूतसङ्गिन्यौ कोटरमकालवृष्ट्या प्रबलपुरोवातया गमिते। तयोः स्थितिं वर्णयति। मधुररवा परभृतिका भ्रमरी च विबुद्धच्यूतसङ्गिन्यौ कोटरमकालवृष्ट्या प्रबलपुरोवातया गमिते। विबुद्धच्यूतसङ्गिन्यौ, अस्तु एतद् वदामि, मधुररवा परभृतिका भ्रमरी च विबुद्धच्यूतसङ्गिन्यौ कोठरम् अकालवृष्ट्या प्रबलपुरोवातया गमिते। पदविभागः न आवश्यकः अत्र, प्रायः एवं सर्वे पृथक् एव सन्ति। अन्वयं वदामि, विबुद्धच्यूतसङ्गिन्यौ मधुररवा परभृतिका भ्रमरी च, पुनः प्रथमपादे वदामि, विबुद्धच्यूतसङ्गिन्यौ मधुररवा परभृतिका भ्रमरी च पुरोवात प्रबलपुरोवातया अकालवृष्ट्या कोटरं गमिते। प्रबलपुरोवातया अकालवृष्ट्या कोटरं गमिते। आङ्ग्ल अनुवादं पठामि। द स्वीट् वाय्स्ड् कुकु एण्ड् द बी, अत्र परभृतिका मालविका कोकिला अस्ति, एषा भ्रमरी अस्ति, बकुलावलिका, कुकु एण्ड् द बी, as they came in contact with the mango tree blossom, have been driven to the hollow by an untimely shower accompanied by a sharp driving wind. Tatra pravala kala vrishti prabala purovataya, prabala purovataha vataha pura puro bhavati iti purovataha iti evam agat artaha tasya. अकालवृष्टिः, काले काले या वृष्टिः भवति तन्न, अकालवृष्टिः अकाले या भवति। अस्तु पदानि पश्यामः। विबुद्धच्यूतसङ्गिन्यौ, एतेषां एतयोः मालविका तथा बकुलावलिकयोः का आशा आसीत्? च्यूतसङ्गिन्यौ इत्युक्ते प्रथमं वदामि, मालविकायाः तुलना कोकिलया परभृतिकया सह, पुनः पुनः कालिदासः अत्र परभृतिका इत्येव मालविकायाः विषये वदति। प्रायः ध्वनिः तत्र पराधीना अस्ति इति सूचयितुं तथा अस्ति। तत् छन्दः अपि कारणं, छन्दोभङ्गः न भवति, तदपि भवति, नो चेत् सः महाकविः, कुत्र किं पदं योजनीयम् इति सम्यक् जानाति। अतः मधुररवा परभृतिका मालविका, अनन्तरं बकुलावलिका भ्रमरी, एतौ किं काङ्क्षन्तौ तत्र आगते? कोकिलः अपि च्यूतवृक्षस्य पल्लवं काङ्क्षति वसन्त ऋतौ, अनन्तरं भ्रमरः अपि तं परितः तद् गुञ्जति भ्रमरः। अत्र परभृतिका भ्रमरी स्त्रीलिङ्गपदानि,
येषा कथं वदति मालविका अतीव मधुरस्वरेण वदति सा मुग्धा अपि अस्ति पराश्रये अस्ति पराधीना अस्ति अतः मधुररवा परभृतिका अनन्तरं बकुलावलिका कथम् अस्ति सा दूती तस्याः कार्यं किं विदूषकः किमपि उक्त्वा प्रेषितवान् अस्ति महाराजस्य सन्देशं सा किं करोति मालविकायाः समीपे आगच्छति पुनः मालविकायाः मनसि या भावना अस्ति किम् अस्ति इति विदूषकं पुनः वदति यथा भ्रमरः पुष्पात् पुष्पं गच्छति तथा एतस्याः कार्यम् अतः भ्रमरी इति तद् अतीव ध्वनिपूर्णः अस्ति अनन्तरं भ्रमरी तथा परभृतिका द्वे अपि चूतवृक्षम् इच्छन्ति इच्छतः अतः तत्र चूतवृक्षः इत्युक्ते महाराजः बकुलावलिका अपि इच्छति इति न किन्तु अत्र द्वावपि तत् महाराजस्य समक्षे द्वावपि आस्ताम् अतः मधुररवा परभृतिका भ्रमरी च विवृद्धचूतसङ्गिन्यौ अनन्तरम् इदानीं तयोः का गतिः प्रबलपुरोवातया अकालवृष्ट्या कोठरं गमिते कोठर इत्युक्ते वृक्षे भवति खलु बिलवत् द होल् तद् कोठरं भवति तत्र अन्धकारः भवति प्रायः तद् केवलं तस्य बहिर्भागः दृश्यते अन्तः ये पक्षिणः वृष्टिकाले तत्र सुरक्षिताः भवन्ति किन्तु अत्र तद् रक्षणविषये किमपि नास्ति तथा सुरक्षिताः इति न सुरक्षिताः सन्ति किन्तु अन्धकारः तत्र यत् जनाः इच्छन्ति तादृशस्थलं न प्रबलपुरोवातया अकालवृष्ट्या कोठरं गमिते ते प्रापिते कथं किं केन कारणेन प्रबलपुरोवातया अकालवृष्टिः वृष्टेः एतद् वर्षाकालः अपि न अकालवृष्टिः ते तत् तं वृष्टिः भवति इत्यपि न तेषां ज्ञानं नासीत् प्रबलपुरोवातः तदुपरि पुरतः अतीव प्रबलवातः वायुः एतेन कारणेन कोटरं गमिते यद्यपि अनिच्छन्त्यौ अपि कोटरं गमिते तत् प्रेषिते वयस्य अपि अत्र उपक्रमस्य कस्याचित् गतिः स्यात् अपि अत्र उपक्रमः इत्युक्ते किमपि उपायस्य आरम्भः कस्याश्चित् गतिः अत्र गतिः अतः कस्याश्चित् त्वमेव शरणम् इति महाराजः विदूषकं वदति वयस्य अपि अत्र उपक्रमस्य कस्याचित् गतिः स्यात् एतस्य कोऽपि उपायः अस्ति वा इति पृच्छति कथं भविष्यति यत् सार सः वदति पुनः किञ्चित् महाराजस्य निराशां जनयति कथं भविष्यति कथं वा उपायः भविष्यति कथं ते स्थापिते इति पुनः वदति यत् सारभाण्डव्यापृता माधविका देव्या यत् सारभाण्डव्यापृता यत् सारभाण्डव्यापृता माधविका देव्या सन्दिष्टा ममाङ्गुलीयमुद्राम् अदृष्ट्वा न मोक्तव्या त्वया हताशा मालविकेति पुनः पठामि यत् सारभाण्डव्यापृता माधविका देव्या सन्दिष्टा मम अङ्गुलीयमुद्राम् अदृष्ट्वा न मोक्तव्या त्वया हताशा मालविका इति केवलं सारभाण्डभूगृहे तस्याः निक्षेपः न तावदेव न अन्यत् किम् अस्ति सारभाण्डव्यापृता माधविका किं शी इस् इन्चार्ज् आफ् दट् प्लेस् व्यापृता इत्युक्ते सारभाण्डगृहस्य रक्षक रक्षिका अस्ति सा माधविका इति तस्याः नाम सा देव्या सन्दिष्टा देव्या धारिण्या सन्दिष्टा आदिष्टा आज्ञा
तया आज्ञा कृता किमिति मम अंगुलीय मुद्राम अदृष्ट्वा तस्याः नागमुद्रिका एका अस्ति अंगुलीयकम् अस्ति मम अंगुलीय मुद्राम अदृष्ट्वा तत् तस्य दर्शनं विना न मोक्तव्या यदा नागमुद्रा नागमुद्रिका दर्श्यते तदा एव मालविकायाः मोचनं नो चेत् इत्युक्ते अतीव तत्र तादृशी स्थितिः अस्ति मोचनस्य कारणम् एव नास्ति सा अतीव सुरक्षिततया तथैव दूरे स्थापिता न मोक्तव्या तस्याः मोचनम् एव नास्ति त्वया हताशा मालविका इति हताशा इत्युक्ते अत्र सा दीना इति अर्थः न हताशा रेच्ड् सा न इच्छति मालविकाम् अतः एवम् उक्तवती त्वया हताशा मालविका न मोक्तव्या केनापि कारणेन न मोक्तव्या यदि मम अंगुलीय मुद्रा दर्शनं भवति यः कोऽपि दर्शयति तदा एव तस्याः मोचनम् इति एतदपि उक्तवती धारिणी अत्र धारिणी तु पट्टमहिषी अत्र एवं मनसि एषः संशयः अपि आगच्छेत् किं महाराजस्यापि एतत् तत्र तस्याः मोचनं कर्तुं न शक्यते वा इति यतः एषा पट्टमहिषी तस्याः अपि अधिकारः अस्ति तस्याः एव एका मितिः अस्ति किन्तु तस्यामेव सा यत्किमपि कर्तुं सा अर्हा अस्ति अतः अत्र तस्याः एव अन्तिम निर्णयः न कोऽपि मध्ये राजा अपि महाराज्ञा अपि महाराजेनापि मध्ये प्रवेष्टुं न शक्यते तद्विषये अतः कष्टमेव अतीव कष्टमेव इति भावः निश्वस्य दीर्घं निश्वस्य सखे किमत्र प्रतिकर्तव्यम् अस्य प्रतिकारः कथं कर्तुं शक्यते कः उपायः एवं पृच्छति विदूषकः सः चतुराति चतुरः विचिन्त्य किञ्चित् मनसि चिन्तयति अस्त्यत्र उपायः अस्त्यत्रोपायः उपायः अस्ति एव असाध्यसाधकः सः अतः अस्ति अत्र उपायः क इव इत्युक्ते किं स्यात् इति कः उपायः सदृष्टिक्षेपं सः किं करोति साक्षात् न वदति परितः पश्यति सदृष्टिक्षेपम् इत्युक्ते तत्र यतः पूर्वम् एतादृशाः प्रसङ्गाः जाताः कोऽपि नास्ति इति महाराजेन सह किमपि उक्तवान् अन्येन श्रुतं तत्सर्वं भवति अतः सदृष्टिक्षेपं कोऽप्यदृष्टः शृणोति अदृष्टः प्रायः वृक्षान्तरितः गुल्मान्तरितः तस्य पृष्ठभागे स्थित्वा कोऽपि शृणुयात् कोऽपि अदृष्टः प्रायः तेषां दर्शनं न भवेत् किन्तु ते शृण्वन्ति अतः तत् कर्णे ते कथयामि सः उपश्लिष्य कर्णे महाराजस्य समीपं गच्छति तस्य कर्णे एवमिव इति वदति स किमपि एवं लब्लब्लब्ला इति किञ्चित् कालं सः वदति महाराजस्य महान् धैर्यं तथा पुनः तस्य आशा पल्लविता सुष्ठु चिन्तितं प्रयुज्यतां सिद्धये सुष्ठु चिन्तितम् अतीव उत्तमः उपायः समीचीनं प्रयुज्यतां सिद्धये अस्तु इदानीं कार्यरतो भव किमर्थं विलम्बः प्रयुज्यतां सिद्धये सिद्धिं प्राप्तुं प्रयुज्यताम् इदानीं प्रवर्ततां तदा जयसेना या गतवती धारिण्याः विषये ज्ञातुं सा पुनः आगतवती प्रविश्य देवा प्रवातशयने देवी निषण्णा रक्तचन्दनधारिणा परिजनहस्तगृहीतेन चरणेन भगवत्या परिव्राजिकया कथाभिः विनोद्यमाना तिष्ठति
आगच्छति सधारिणीं दृष्ट्वा आगतवती अतः क्व क्व इति प्रश्नस्य उत्तरं देवा प्रवातशयने प्रवातशयन इत्युक्ते यथा सा पीड़िता अस्ति अतः किञ्चित् प्रवात इत्युक्ते वेरी वेंटिलेटेड आर एरी प्लेस वेर इट इज वेरी वेल वेंटिलेटेड यत्र वायु सुगम वायु संचारः अस्ति सर्वं तादृश स्थलं उत्तम स्थलं देवी निषण्णा सा उपविष्टा अस्ति अनन्तरं रक्तचन्दनधारिणा परिजन हस्तगृहीतेन सा तु सामान्य स्त्री न अतः इदानीं तस्याः पादवेदना इत्युक्ते स एव महान् विषयः राजप्रासादे रक्तचन्दनधारिणा परिजन हस्तगृहीतेन एतद् एतत् चित्रं मनसि कल्पयन्तु जयसेना किं वदति इति महाराणी महाराज्ञी तत्र एकत्र प्रवातशयनम् इत्युक्ते इट् केन् बि अ बाल्कनी आर् पोर्टिको आर् सम् सच् प्लेस् निषण्णा सा उपविष्टा अस्ति कथम् उपविष्टा अस्ति तस्याः पादः परिजन हस्तगृहीतेन चरणेन परिजनः तस्य सखीजनाः अथवा एकया तस्य पादः गृहीतः अनन्तरं तस्याः हस्ते किम् अस्ति रक्तचन्दनलेपः अस्ति सा महाराज्ञीं तद् लेपं लेपयन्ती आसीत् एकस्मिन् हस्ते चन्दनलेपः अस्ति अन्यस्मिन् हस्ते धारिण्याः पादं गृहीतवती गृहीतेन चरणेन अनन्तरम् एवम् उपविष्टवती धारिणी भगवत्या परिव्राजिकया सा ज्ञानी पंडिता अस्ति परिव्राजिका सा किं कुर्वती अस्ति कथाभिः विनोद्यमाना तिष्ठति सा एवमेव तस्याः पीडा शमनार्थं विनोदकथाः श्रावयति तत् शृण्वती अस्ति एवं वदति अत्र रक्तचन्दनविषये अहं किञ्चित् ज्ञातुम् इच्छामि स्म तत् पठितवती this red sandalwood also called as raktachandana it's a native of India it is used for skin care and cosmetic purposes it has anti inflammatory and healing properties boils cuts wounds even sprains and moreover very very special for swelling or any such ailments it is also called as shothahara shotha is swelling The other property of this Rakta Chandana is that. So it has a cooling and a very relaxing properties and it also heals headaches, removes excessive dryness of skin, makes it soft, supple and glowing. And even in the oil form it is used, even to this day, Rakta Chandana Thailam api, kintu tad ativa tikshnam asti ataha kevalam bindudvayam बहु जलम अधिक प्रमाणे स्वीकृत्य केवलम एकम अथवा बिंदु द्वयम् स्थापयित्वा तस्य उपयोगः करणीयः इति अपि अस्ति एंड दिस दैट रक्तचंदना इट्स दैट वुड पार्ट प्रेजेंट एट द सेंटर ऑफ द ट्रंक इट्स कॉल्ड एज द हार्ट वुड एंड दैट वन इज यूज्ड फॉर मेडिसिनल पर्पसेस न तत्र कालिदासस्य पुनः पुनः तदेव मम मनसि रक्तचन्दनविषये अत्र वदति तस्याः वेदनायाः कथं परिहारः तस्य चिकित्साक्रमः कः इति अतः तद् उक्तवती तस्य अत्र स्थगयामः विबुद्धच्यूतसङ्गे एकवारम् सत्यं श्रुतिः दृष्टिः स्पर्शः तथैव ज्ञानेन्द्रियाणां यथा अस्माकं विषय ज्ञानं भवति
प्रथमं प्रथम श्रवण ज्ञानम एव प्रथमं इति वदामः सोपानानि भवन्ति यत् किमपि भवतु यदि वयं नूतन भाषां नूतन विषयं पठितुम् इच्छामः तद्विषये प्रथमं किम् आवश्यकं श्रवण संस्कारः इत्येव अस्ति श्रवणम् अनन्तरं तस्य एतत् मुखेन तस्य पुनः पुनरुच्चारणम् अनन्तरं पठनं तद्दृष्टि संबंधितं अनन्तरं लेखनं तद् स्पर्श एवं ज्ञानेन्द्रियाणां एतस्य विषयः इति तत्र अर्थ बहवः अर्थाः सन्ति अत्र विषय इति इन्द्रियाणां यत् कार्यमस्ति तस्यापि विषय इति पदमस्ति अतः तस्य प्रथमं श्रवणं अनन्तरं दृष्टिः अनन्तरं स्पर्शः एवम् एतेन क्रमेण अपि भवति सत्यम् विबुद्ध चूत संगिन्यौ वा विबुद्ध इति तत्र विकसितः इति अर्थं विकसितः चूत इत्युक्ते आम्र आम्रवृक्षस्य संगं कांक्षन्तौ इति विबुद्ध इति पदस्य विकसितस्य विकसितः इत्युक्ते इदानीं वसंत ऋतौ आम्रवृक्षः तत्र किसलयाः भवन्ति अनन्तरं पुष्पाणि भवन्ति अनन्तरं आम्र फलानि भवन्ति अतः विकसितः इति अर्थं भवति तत्र अन्यत् किम् अन्यः कः प्रश्नः तावदेव इति मन्ये अस्तु अत्र स्थगयामः अग्रिम बुधवासरे पुनः विदूषकस्य उपायः अतीव रोचकप्रसङ्गः अस्ति विदूषकः विदूषकस्य उपायः कः इति केवलं महाराजस्य कर्णे सः कथयति वयं न श्रुतवन्तः वयं न ज्ञातवन्तः अपि इदानीं परश्वः पश्यामः तस्य उपायः कः कथं करोति तस्य अभिनयस्य पराकाष्ठां पश्यामः परश्वः अस्तु शान्तिमन्त्रेण समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादाः शुभसायं लक्ष्मितं शुभरात्रि कः वदति अत्र अस्तु